नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतीय तत्त्वचिन्तां गुरुदेवकृतिश्च आधुनिकमनुजस्य जीवितचर्चया साकं प्रवृत्तिबद्धं नीतः मुनिवैद्यः नारायणप्रसादमहोदयः एप्रिल् मासस्य 25 दिने समाधिम् अगात्। श्रीनारायणगुरुदेवस्य दर्शनानि गोलान्तरतले लालित्येन शास्त्रीयतया च अयं महाशयः व्याख्यानम् अकरोत्। 88 वयस्कः सः नारायणगुरुकुलस्य अध्यक्षश्च आसीत्। നടരാജഗുരോः नित्यचैतन्ययतेश्च शिष्यत्वं स्वीकृत्य आत्मीयमार्गं सञ्चरन् अयं ज्ञानमार्गस्य महत् प्राधान्यम् अदात् च। राष्ट्रं 24-द्विसहस्रतमे वर्षे पद्मश्री पुरस्कारं दत्त्वा महाशयमिमं समादरत्। ब्रिटन् राज्ये केरलीय मद्यसंरम्भकः बिनु माणि इति युवा स्वस्य ഒറ്റക്കൊമ്പൻ इति प्रादेशिक मद्यस्य वाट् इति नाम केरले विख्यातस्य मद्यस्य नाम्नि पुरस्कारान् अलभत। कैरल्यां कोळिकोड मण्डले कोडञ्चेरी देशीयः बिनुमाणि महोदयः लण्डन् नगर्यां 2024 वर्षे वैद्यकीयपरिचारकवृत्त्यर्थम् आगतः आसीत्। कोळिकोड मण्डले स्वस्य ग्रामे पर्वतगिरिप्रदेशेषु लभ्यमानानाम् अमला जातिका करुगपट्ट पदिमुखं प्रभृतीनां प्रधानकार्षिकविभवानां सङ्कलनेन अनेन विकासितम् ഒറ്റക്കൊമ്പൻ इति प्रादेशिकवाट् मद्यस्य एव पुरस्कारान् अलभत। आगोलतले सञ्जातायां प्रतियोगितायाम् अस्य ഒറ്റക്കൊമ്പൻ इति चिह्नस्य इतर प्रमुख मद्यचिह्नसङ्घान् विरुध्य 3 पुरस्कारान् अलभत। अस्य भार्या श्रीमती टिण्डु जोय् महोदया अप्पायीस् लिमिटेड् इति चिह्नस्य भागभाक् भवति। इमे दम्पती पुरस्कार आदृत्वेन सम्यक् सन्तुष्टौ स्तः। अभिनन्दनानि। धन्यवादः।